प्रिय भक्तों नमस्कार। नवरात्रि के 8वें दिन माता महागौरी की पूजा की जाती है। देवी महागौरी माँ दुर्गा का 8वां स्वरूप है। शास्त्रों के अनुसार भगवान शिव के वरदान से देवी को अति गौर वर्ण प्राप्त हुआ। जो कोई भक्त नवरात्रि के 8वें दिन माँ महागौरी की पूजा अर्चना करते हैं, उनके जीवन में सुख समृद्धि धन संपदा के साथ उन्हें लंबी आयु का वरदान प्राप्त होता है। इस वीडियो के माध्यम से हम आपको माँ महागौरी के मंत्र, स्तोत्र, कवच आदि का पाठ बता रहे हैं। श्रद्धा भाव से श्रवण करें। ओम देवी महागौर्यै नमः। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान् महादेव प्रमोददा। वंदे वांछित कामार्थम चंद्रार्धकृत शेखरां सिंहारूढ़ां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टांबर परिधानां मृदुहास्यां नानालंकार भूषितां मंजीरहार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्लवदनां पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चंदन गंधलिप्तां सर्वसंकटहंत्री त्वं धनैश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुख शांतिदात्रीं धनधान्य प्रदायिनीं डमरूवादन प्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमंगला त्वं हि तापत्रय विनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान् महादेव प्रमोददा। वंदे वांछित कामार्थम चंद्रार्धकृत शेखरां सिंहारूढ़ां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टांबर परिधानां मृदुहास्यां नानालंकार भूषितां मंजीरहार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्लवदनां पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चंदन गंधलिप्तां सर्वसंकटहंत्री त्वं धनैश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुख शांतिदात्रीं धनधान्य प्रदायिनीं डमरूवादन प्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमंगला त्वं हि तापत्रय विनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्।
ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददां। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां, अष्टमदुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरूवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददां। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां, अष्टमदुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरूवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः।
ललाट कर्णो हूँ बीजम पातु महागौरी माम नेत्रग्राणो कपोल चिबुक फट पातु स्वाहा माम सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान महादेव प्रमोददा वंदे वांछित कामार्थम चंद्रार्धकृतशेखरां सिंहारूढ़ां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टांबर परिधानां मृदुहास्यां नानालंकारभूषितां मंजीरहार केयूर किंकिणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूँ बीजं पातु महागौरी मां नेत्रग्राणो कपोलचिबुक फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान महादेव प्रमोददा वंदे वांछित कामार्थम चंद्रार्धकृतशेखरां सिंहारूढ़ां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टांबर परिधानां मृदुहास्यां नानालंकारभूषितां मंजीरहार केयूर किंकिणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूँ बीजं पातु महागौरी मां नेत्रग्राणो कपोलचिबुक फट पातु
स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभम दद्यान्
महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां
महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां
वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरूवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां
नानालंकार भूषितां मंजीर हार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्लवदनां पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चंदन गंधलिप्तां सर्वसंकटहंत्री त्वं धनैश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालंकारभूषितां मंजीरहार केयूर किंकिणी रत्नकुंडलमंडितां प्रफुल्लवदनां पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददां वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालंकारभूषितां मंजीरहार केयूर किंकिणी
रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रग्राणो कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मंजीरहार केयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रग्राणो कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मंजीरहार केयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं
कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी
ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणो कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो हूं बीजं पातु महागौरी मां नेत्रघ्राणो कपोलचिबुको फट पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहार केयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं
डमरूवादन प्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमंगला त्वं हि तापत्रय विनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ।